The contents of this video is prohibited from copying or distribution without explicit permissions from Vedic Music Production. For fair usage of this content, contact vmp112358@gmail.com. जन्मस्थिति वंशपिधानानुग्रहानुगु या करोति स्वसंकल्प तस्यै देवे नमो नमः वर्णाश्रमाणां सांकरकारिणः पापिनो जनान् निहन्त्यात्याति तीक्ष्णास्त्वैस्तस्य देवे नमो नमः नागमैश्च नवदैश्च न शास्त्रैर्न च योगिभिः वेद्याया च स्वसंवेद्या तस्यै देवे नमो नमः रहस्यानाय वेदान्तैस्तत्त्वविद्भिर्मुनीश्वरै परं ब्रह्मोति आख्याता तस्यै देवे नमो नमः हृदयस्थापि सर्वेषां यान केनापि दृश्यते सूक्ष्मविज्ञानरूपायै तस्यै देवे नमो नमः ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः यत्तानैकपरा नित्यं तस्यै देवे नमो नमः यच्चरणभक्ता इन्द्राद्या यदाज्ञामेव बिभ्रति साम्राज्यसम्पदीशायै तस्यै देवे नमो नमः वेदानिश्वसितं यस्यावीक्षितं भूतपञ्चकं स्मितं चराचरं विश्वं तस्यै देवे नमो नमः सहस्रशीर्षा भोगीन्द्रो हरित्रिं तु यदाज्ञया धत्ते सर्वजनाधारां तस्यै देवे नमो नमः ज्वलत्यग्निस्तपत्यर्को वातो वाति यदाज्ञया ज्ञानशक्तिस्वरूपायै तस्यै देवे नमो नमः पञ्चविंशति तत्त्वानि मायाख्यञ्चुक् पञ्चकं यन्मयं मुचय प्राहुस्तस्यै देवे नमो नमः शिवशक्तीश्वराश्चैव शुद्धबोधा सदाशिवः यतुन्मेष विभेदा स्युस्तस्यै देव्यै नमो नमः कूर्मन्त्रो देवता च तत् प्राणाश्च पञ्चधा या विराजति चिद्रूपा तस्यै देवे नमो नमः सर्वात्मनामान्तरात्मा परमानन्दरूपिणी श्रीवित्तेति स्मृता वातु तस्यै देवे नमो नमः दर्शनानि च सर्वाणि यदङ्गानि विदुर्बुधाः तत्तन्नियमयुपाये तस्यै देवे नमो नमः या भाति सर्वलोकेषु मणिमन्त्रौषधात्मना तत्त्वोपदेशरूपाये तस्यै देवे नमो नमः दर्शनानि च सर्वाणि यदङ्गानि विदुर्बुधा तत्तन्नियमयुपाये तस्यै देवे नमो नमः या भाति सर्वलोकेषु मणिमन्त्रौषधात्मना तत्त्वोपदेशरूपाये तस्यै देवे नमो नमः देशकालपदार्थात्मा यद्यतस्तु यथा यथा तत्तत्त्वेन या भाति तस्यै देवे नमो नमः हे प्रतिभटाकारा कल्याणकुलशालिनी विश्वोत्तीर्णोक्ति चाख्यता तस्यै देवे नमो नमः इति स्तुत्वा महादेवी कातालोकपितामह भूयो भूयो नमस्कृत्य सहसा शरणं ततः
support us, please like VMP. Subscribe it. Follow it on Facebook and Instagram.